व्याख्या मुद्रां करसरसिजैः पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानः श्रीरमृतविशदैरंशभिः प्लावयन्माम् आविर्भूयाद्दनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने तापत्रय विनाशाय श्रीकृष्णाय वयं नुमः। संस्कृत शौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृतशौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते तस्मिन् महाभाष्यव्याख्याने। मान्याः, साम्प्रतं महाभाष्यस्य षष्ठाध्यायस्य तृतीयपादस्य विचारः चलति। तत्रापि साम्प्रतं स्त्रियाः पुंवद्भाषितपुष्कादनुं समानाधिकरणे स्त्रियामपूर्णिप्रियादिषु इति सूत्रस्य विचारः चलति। अद्य तावत् यः विचारः प्रवर्तते तत् विषये एवं वक्तव्यमस्ति यत् पुंवद्भाव विषयकम् एतद् व्याख्यानम् अधिकम् अत्र जायमानं वर्तते। तद्विषये एव अत्र पूर्वम् एतस्मिन् सूत्रे तावत् यः विचारः सञ्जातः तत्र भाषित पुंस्कात् इदं कथम् इति विज्ञाते एतद्विषये विचारः सञ्जातः। अनन्तरम् अत्र उङ्ग्रहणं किमर्थं कृतं तद्विषये विचारः सञ्जातः। अथ च अनूङ् इत्यस्य किं तात्पर्यम् इति विषयेपि विचारः सञ्जातः। अनन्तरं पुंवद्भावे स्त्रीग्रहणं किमर्थं स्त्रियामपूर्णिप्रियादुषि अत्र एवं भूतः विचारः अत्र प्रवर्तितः। तत्र अनेके दोषाः अपि दत्ताः सन्ति। तस्मिन्नेव प्रकरणे अत्र एकं वार्तिककारेण पठितं वतण्ड्यादिषु पुंवद्वचनम्। वतण्ड्यादिषु पुंवद्भावः वक्तव्यः। अत्र प्रश्नः भवति। भवान् कथयति वतण्ड्यादिषु पुंवद्भावः वक्तव्यः, तर्हि वतण्डी इति शब्देन केषां ग्रहणं करणीयं भवति? के तावत् वतण्ड्यादयः इति प्रश्नः भवति। के पुनः वतण्ड्यादयः? तदा उच्यते भाष्यकारेण लुक् अलुक् अस्त्री प्रत्यय विषय द्विस्त्री प्रत्ययाः एते विषयाः भवन्ति अत्र वतण्ड्यादि विषये। यदा यत्र लुक् भवति स्त्री प्रत्ययः लुक् भवति, यः प्रत्ययस्य लुक् भवति, यथा गार्ग्यो वृन्दारिकाः। अत्र गार्ग्यः अत्र गर्गशब्दात् अपत्यार्थे गर्गादिभ्यो इति सूत्रेण यः प्रत्ययः भवति। या तदा बहुत्ववीक्षायां य इत्यस्य लुक् भवति, अतः गर्गाः इति भवति। तो गार्ग्यो वृन्दारिकाः गर्गवृन्दारिकाः इति भवति। अत्र गार्ग्यघटकस्य यकारस्य अत्र प्रत्ययस्य लोपः भवति, अतः लुकः उदाहरणं भवति। गर्गवृन्दारिकाः यत्र लुक् भवति प्रत्ययस्य। प्रश्नः भवति यत्र पुंवद्भावेन किं क्रियते? गार्ग्योः वृन्दारिका इत्युक्ते गर्गशब्दात् स्त्रीत्ववीक्षां गर्गस्य अपत्यं स्त्री इति विग्रह्य अत्र यः प्रत्ययः भवति। अनन्तरं ङि प्रत्यये कृते सति गार्गी इति रूपं भवति। बहुत्ववीक्षायां गार्गी गार्ग्यौ गार्ग्यः इति गार्ग्यः इति रूपं भवति। गार्ग्यः वृन्दारिकाः गार्ग्यश्च ताः वृन्दारिकाः इति एवं रूपेण अत्र समासे सति गर्गवृन्दारिकाः इति भवति। अत्र स्त्रीप्रत्ययस्यापि लुक् भवति, अथ च यः प्रत्ययस्यापि लुक् भवति। किन्तु यत्र स्त्रीप्रत्ययस्य लुक् न भवति, अपितु अत्र स्त्री प्रत्ययस्य
तावत् किं जायते अत्र स्त्री प्रत्ययस्य अत्र पुंवद्भावेन निवृत्ति भवति यह प्रत्ययस्य लुकः निवृत्तिर्भवति एवं स्थितिः वर्तते गार्ग्यो वृन्दारिकाः गर्गवृन्दारिकाः अतएव अत्र प्रश्नः भवति अत्र पुंवद्भावः क्रियते तो यह प्रत्ययः वर्तते तस्य तो यह प्रत्ययस्य लोपः भवति बहुत्ववीक्षायां स्वयमेव तत्सूत्रं वर्तते तेन सूत्रेण तस्य निवृत्तिः स्वयमेव जायते तर्हि अत्र पुंवद्भावेन किं क्रियते इति प्रश्नः जागर्ति तदा उच्यते पुंवद्भावेन स्त्री प्रत्ययस्य निवृत्तिर्भवति इति मुख्यं तात्पर्यं वर्तते यदा पुंवद्भावः भवति तदा स्त्री प्रत्ययस्य निवृत्तिर्जायते यतोहि बहुत्वविवक्षायां तावत् अत्र ययोश्च इति सूत्रं वर्तते ययोश्च इति सूत्रेण ययोश्च क्षम्यताम् तो ययोश्च इति सूत्रेण गोत्रे यत् यय अय अयन्तम् ययन्तम् अयन्तम् च तदवयवोः एतयोः लुक् स्यात् बहुत्वविवक्षायां तेन गर्गाः वत्स्याः इति भवति अत्रापि तथैव स्यात् अद्य स्त्री प्रत्ययस्य निवृत्तिः अत्र लुका स्यात् क्षम्यतां पुंवद्भावेन स्यात् इत्थम् अत्र विचारः सञ्जातः तदा प्रश्नः भवति कथं निवृत्तिः भवति स्त्री प्रत्ययस्य पुंवद्भावेन तदा उच्यते अर्थः अनिवृत्तः स्त्रीत्वम् पुंवद्भावेन स्त्री प्रत्ययस्य निवृत्तिर्भवति अर्थस्य निवृत्तिर्न भवति इत्यर्थः अर्थः अनिवृत्तः स्त्रीत्वम् तस्य अनिवृत्तत्वात् केन यः शब्दः न श्रूयेत अत्र यः शब्दस्य यः श्रवणं न भवति स्त्री प्रत्ययस्य अनिवृत्तत्वात् स्त्री अर्थस्य अनिवृत्तत्वात् तर्हि केन यः शब्दः न श्रूयेत तदा उच्यते अस्त्रियाम् इति हि लुक् उच्यते यतोहि स्त्रीलिङ्गे लुक् न भवति अस्त्रियां लुक् भवति अत्र लुक् विधायकं यत् शास्त्रं वर्तते तत् स्त्रीभिन्नर्थे अत्र लुक् भवति अत्र कथं लुक् जायते इति प्रश्नः भवति लुक् स्त्रियाम् इत्यनेन चेत् अत्र ईकारे परतः लुक् विधीयते तदा इकारे पुंवद्भावेन निवर्तिते यकार निवृत्तौ कर्तव्यां स्थानिवत् प्रसंगश्च इति स्थानिवद्भावेन प्रतिषिद्धे वातण्ड्यधारिका एवं रूपेण तत्र प्रयोग सिद्धिः स्यात् इति तात्पर्यम् एवमेव अत्रापि तथैव स्यात् इति अत्र उक्तं वर्तते एवं अत्र लुक् विषये चिन्तनं वर्तते अलुक् विषये इत्यापि चिन्तनमस्ति यथा वतण्डी वृन्दारिका वतण्डी चासौ वृन्दारिका इति वतण्डी वृन्दारिका अत्र वतण्डी वृन्दारिका वातण्ड्य वृन्दारिका इति भवति अत्र अलुक् भवति अत्र लुक् नैव जायते अत्रापि तथैव प्रश्नः भवति अत्र पुंवद्भावेन किं क्रियते तदा उच्यते स्त्री प्रत्ययस्य निवृत्तिः अत्रापि भवति अर्थः अनिवृत्तः स्त्रीत्वं तस्य अनिवृत्तत्वात् लुक् स्त्रियां वतण्डाच इति यकारस्य लुक् प्राप्नोति किन्तु अत्र लुक् न भवति अत्र अलुक् भवति तेन वातण्ड्य वृन्दारिका इति रूपं जायते अलुकत्वात् लुकि सति तत्र वतण्डी वृन्दारिका इति जायते अत्र एवं बोध्यम् एतद्विषये यत् अत्र लुक् वा अलुक् वा कथं जायते इति तावत् विचारणीयं भवति तद्विषये अत्र चिन्त्यते यतोहि अत्र वतण्डाच इति यत् सूत्रं वर्तते तत्
वतंडाच्च इति सूत्रम अत्र यय प्रत्ययस्य विधानं करोति। वतंडस्य अपत्या स्त्री वातंडी इति भवति। एवं स्त्री विषये तत्र अत्र लुक् भवति वातंडी वतंडी इति भवति। यतो हि सारंगवाद्य गणे इत्यस्य पाठात् अत्र ङीन् प्रत्ययः भवति, तदा अत्र लुक् जायते। लुक् स्त्रियाम् इत्यनेन सूत्रेण तत्र लुक् भवति, तेन वतंडी इति भवति। अत्र च बहुत्ववीक्षायां ञयोषि इत्यनेन लुक् भवति, यथा पूर्वमुक्तम् आसीत्, किन्तु स्त्रियां न भवति। स्त्रियां विषये अत्र न जायते, अतएव तत्र उक्तम् आसीत्। यत् स्त्री प्रत्ययस्य निवृत्तिर्भवति, अर्थः अनिवृत्तः स्त्रीत्वं तस्य अनिवृत्तात् केन यः शब्दः न श्रूयेत, अर्थात् कथं यकारस्य लोपः भवति, यतो हि तत्र न जायते। स्त्रियाम् इति लुक् उच्यते, तर्हि कथम् अत्र लुक् जायते इत्येवं रूपेण तत्र चिन्तनम्। अलुक विषये भी वतंडी वृंदारिका वातंड्य वृंदारिका अत्र एवं रूपम सिद्ध्यति। वतंडी वृंदारिका इति भवति वतंडाच्च इति सूत्रेण यदा अत्र लुक् स्त्रियाम् इति सूत्रेण यदा लुक् भवति, यदा लुक् न भवति तर्हि वातंड्य वृंदारिका इति जायते। पुंवद्भावेन अत्र किं भवति, स्त्री प्रत्ययस्य निवृत्तिः भवति, अर्थः अनिवृत्तः स्त्रियं तस्य अनिवृत्तात् लुक् स्त्रियां वतंडाच्च इति यकारस्य लुक् प्राप्नोति। कथं तस्य लुक् न भवति इत्यपि चिन्तनं जायते। अग्रे उच्यते यदि पुनः अयम् ईकारः एव लुक् उच्येत, अत्र पुंवद्भावे सति ईकारस्य लोपः भवति, अर्थात् ङीन् प्रत्ययस्य एतस्य लोपः भवति, तदा ईकारग्रहणं कर्तव्यम्। यदा अत्र लुक् इत्युक्ते पुंवद्भावेन अत्र ईकारस्य लोपः भवति इति वक्तुं शक्यते। तेन किं स्यात्, तदा ईकारग्रहणं कर्तव्यं स्यात्। ईकारस्य लोपः भवति एवं रूपेण करणीयं स्यात् पुंवद्भावस्य स्थाने। उच्यते न कर्तव्यं, तथा न करणीयं। किमर्थं, क्रियते न्यास एव, अत्र एवं भूतः न्यासः एव कर्तव्यः। कथं, प्रश्लिष्टनिर्देशोऽयं स्त्री इति स्त्री, स्त्री प्रत्यय इति लिखितं वर्तते। स्त्री इति स्त्री, स्त्रियाम् इति ईकार विधौ अप्रत्ययकस्य पाठः क्रियते। वतंडा इति ईकार विधौ अप्रत्ययकस्य प्रत्ययरहितस्य पाठः क्रियते वतंडा इति। सारंगरवादौ वै सप्रत्ययकस्य पाठः करिष्यते। सारंगरवादौ तत्र सप्रत्ययस्य वातंड्य इत्यस्य तत्र पाठः करणीयः स्यात्। तेन किं जायते, स वै तत्र सप्रत्ययकस्य पाठः कर्तव्यः, अन्तरङ्गत्वाच्च लुक् प्राप्नोति। अत्र लुक् न भवति, अलुक् एव जायते। एवं रीत्या अत्र वातंड्य वृंदारिका इति रूपं जायते। अस्त्री विषये लुक् अलुक् अस्त्री विषये, अस्त्री विषये इत्युक्ते यथा कौण्डी वृषि वृंदारिका इति कौण्डी वृष्य वृंदारिका, अत्रापि ञय प्रत्ययः वर्तते। कौण्डी वृषि इति शब्दः, वृंदारिका इति कौण्डी वृषि वृंदारिका इति कौण्ड वृष्य वृंदारिका। अत्र पुंवद्भावेन किं कृते, स्त्री प्रत्ययस्य निवृत्तिः क्रियते, अर्थः अनिवृत्तः स्त्रीत्वं तस्य अनिवृत्तत्वात् केन यः शब्दः श्रूयेत इत्यपि प्रश्नः अत्र जायते। अत्रापि उच्यते यत् अत्र अस्त्रियाम् इत्युक्ते अत्र ञ प्रत्ययः विद्यते, अर्थात् यकारोत्तर यकारोत्तर अकारः ञ प्रत्ययः। येन अत्र तस्य तादृशस्य विधानं वर्तते। अत्र एवं अत्र प्रत्ययस्य यद् विधानं तत् कथं भवति इत्यपि अत्र चिन्तनीयमस्ति। कथम् अत्र ञ प्रत्ययः अथ च
केन सूत्रेण तस्य तथा भूतस्य प्रत्ययस्य अत्र विधानं भवति इति अत्र चिन्तनीयं वर्तते। तद्विषये अत्र उच्यते यत् अत्र एतद्विषये अत्र सूत्रमस्ति येन सूत्रेण तथा भूतस्य प्रत्ययस्य अत्र विधानं जायते। एवं भूतस्य तत्र एवं तत्र अस्त्रियां हि अत्र इञौ प्रत्ययस्य विधानं भवति अस्त्री विषय अत्र इञौ प्रत्ययस्य अत्र विधानं जायते। अत्र वृषि शब्दात् कौण्डी वृषि शब्दात् तेन कौण्डी वृष्य वृन्दारिका इति रूपं भवति। स्त्री प्रत्ययस्य अत्र निवृत्तिस्तु जायते किन्तु अर्थस्य निवृत्तिर्न भवति, केवलं स्त्रीत्वं तत्र तिष्ठत्येव। तस्य अनिवृत्तत्वात् अत्र केन यः शब्दः श्रूयेत अर्थात् यदा लोपः भवति यः प्रत्ययस्य तर्हि तस्य श्रवणं कथं स्यात् इति प्रश्नः जागर्ति। अस्त्रियाम् इति हि यौ प्रत्युभिते अर्थात स्त्री भिन्ने विषये एव अत्र य प्रत्ययस्य अत्र विधानं जायते। एवं अयं प्रश्नः तथैव अत्र द्वि स्त्री प्रत्यय विषये भवति यथा गार्ग्याणि इत्यत्र अत्र गर्गस्य अपत्यं पुमान् अत्र गार्ग्यः भवति। गार्गस्य गोत्रापत्यं स्त्री गार्ग्यायिणी इति भवति। अत्र स्त्री प्रत्ययद्वयम् प्रथमः स्त्री प्रत्ययः अत्र य प्रत्ययः, द्वितीयः य प्रत्ययः तत्र स्त्री प्रत्ययः अत्र ठक् तत्र क्षमतां तत्र अत्र श्फ प्रत्ययः भवति। श्फ प्रत्यये सति अत्र गार्ग्याणि इति रूपं जायते। तो तेन एवं एतस्य स्वरूपम् अत्र तिष्ठति। श्फ प्रत्ययः अत्र जायते स्त्री प्रत्यय। श्फ प्रत्ययस्य अत्र सत्वात् अत्र गार्ग्याणि इति रूपं सिद्ध्यति। श्फ प्रत्ययस्य विधानं यत् जायते तत्प्रत्यय स्त्री प्रत्यय विषये तत्प्रत्ययस्य विधायकं यत् सूत्रं वर्तते तत् सूत्रमस्ति अत्र प्राचां श्फ तद्धिते। प्राचां श्फ तद्धितः इति सूत्रेण श्फ प्रत्ययस्य विधानं भवति। अनन्तरं षिद्गौरादिभ्यः सित् इङीष् प्रत्यये कृते सति अत्र गार्ग्याणि इति रूपं सिद्ध्यति। यत्र स्त्री प्रत्ययः भवति अत्र श्फ प्रत्ययः एवं षिद्गौरादिभ्यः सित् सूत्रेण विहितः अत्र यः प्रत्ययः सः भवति। षिद्गौरादिभ्यः इति सूत्रेण अत्र ङीष् प्रत्ययस्य विधानं भवति। स्त्री प्रत्ययद्वयं नाम श्फ प्रत्ययः ङीष् प्रत्ययः इति प्रत्ययद्वयम्। एवं रूपेण अत्र द्विस्त्री प्रत्ययस्य विषयः भवति। गार्ग्याणि वृन्दारिका इति गार्ग्य वृन्दारिका। अत्र मुङ्गद्भावे गार्ग्य इति स्वरूपं भवति। श्फ प्रत्ययस्य
ङीष प्रत्ययस्य च निवृत्तिर्जायते पुंवद्भावेन। अत्रोच्यते अत्र पुंवद्भावः न प्राप्नोति। किं कारणं? भाषित पुंस्कादनुगः समानाधिकरणे उत्तरपदे पुंवद्भावः भवति इति भवान् कथयति। यच्चात्र भाषित पुंस्कात् परं नैतत् उत्तरपदे, यच्च उत्तरपदे न तद्भाषित पुंस्कात् परम एवं रूपेण अत्र सत्त्वात् अत्र पुंवद्भावस्य प्राप्तिर्न भवितुमर्हेत् एवं अत्र भाष्यकारः प्रतिपादयति। एतस्य सर्वस्य विषये किञ्चित् चिन्तनं कैयटस्यापि वर्तते। कैयटः पूर्वं तत्र यत् प्रतीकं भाष्ये वर्तते यदि पुनः इति, यदि पुनः इति कथनं कुत्र वर्तते? तत्र यदि पुनः अयम् ईकारः एव लुग् उच्येत इति यद् भाष्यग्रन्थः वर्तते तद्विषये अत्र कैयटः कथयति। लुक् स्त्रियाम् इत्यनेन चेत् ईकारे परतः लुक् विधीयते तदा ईकारे पुंवद्भावे निवर्तिते यकार निवृत्तौ कर्तव्यायां स्थानिवत् प्रसंगश्च इति स्थानिभावे प्रतिषिद्धे वातंड वृंदारिक इति सिद्ध्यति भावः, अर्थात एव रूपेण तस्य प्रयोगस्य सिद्धिर्भवितुम् अर्हति। प्रश्लेष विषयेपि तत्र चिन्तनं कृतं वर्तते। कथं प्रश्लेष निर्देशः? स्त्री इति स्त्री एवं रूपेण स्त्री इत्यत्र स्त्रियां यः ईकारः तस्मिन् परतः इत्यर्थः, तस्मिन् परे अपि लुक् भवति इत्येवम् एतस्य तात्पर्यं जायते। एकादेशस्य पूर्वान्तवद्भावात् स्त्रियः इति इयङादेशः अत्र कृतः वर्तते। एवं रूपेण स्त्रियाम् इति रूपं सिद्ध्यति। ईकार विधौ इत्यस्य तात्पर्यं वर्तते सारङ्गरवादिगणे वतण्ड शब्दः कृत यय लुक् पठ्यते। वतण्ड इति रूपेण सारङ्गादिगणे पठितः यत्र यय प्रत्ययस्य लुक् जातः वर्तते। ततश्च अकृते लुकि ईकारः नास्ति, अकृते च ईकारे लुकः अप्रसंगः इति इतरे शास्त्रे दोषप्रसंगः इति मत्वा तत्र एतत् उदाहरणम् अत्र दत्तं वर्तते। अन्तरङ्गत्वाच्च इति यः भाष्यग्रन्थः वर्तते अत्र उक्तमस्ति यत् अंतरंगत्वाच्च लुक् प्राप्नोति अलुक् सवै तत्र सप्रत्ययस्य पाठः कर्तव्यः। अंतरंगत्वाच्च लुक् प्राप्नोति इति अंतरंगत्वाच्च इति प्रतीकमादाय अत्र कैयटः कथयति। उत्तरपदम् अनपेक्ष लुक् विधीयमानः अंतरंगत्वात् प्रागेव स्त्री प्रत्यय निवृत्तेः प्राप्नोति इति तात्पर्यम्। अर्थात उत्तरपदस्य अपेक्षां तत्र अस्वीकृत्य विधीयमानः लुक् अंतरंगत्वात् स्त्री प्रत्यय निवृत्तेः प्रागेव प्रवर्तते। तत्र एतत् स्यात् निमित्ताभावात् लुक् निवर्तिष्यते। निमित्ताभावात् लुकः अपि निवृत्तिः स्यात्, किन्तु एवं भूतं स्वरूपं नास्ति। कथं? नहि एषा परिभाषा सर्वत्र आश्रियते। यान् इत्यादौ निवृत्तायामपि प्रकृतौ प्रत्ययस्य अनिवर्तनात् असिद्धं बहिरंगम् अन्तरंगे इति इकार निवृत्तेः असिद्धत्वाच्च इत्युक्तं। तत्र कौण्डीवृष्य वृन्दारिका इति विषये तत्र कैयटः कथयति। स्त्रीत्वस्य अनिवर्तनात् वातच् फयोरस्त्रियाम् इति सूत्रं वर्तते। व्रातच् फयोरस्त्रियाम् इति सूत्रेण अत्र यो प्रत्ययस्य विधानं प्राप्नोति। गार्ग्याणि इति विषये उक्तं। स्फस्योत्तरपदेन आनन्तर्याभावात् पुंवद्भावेन निवृत्तिर्न प्राप्नोति। ङीषः तु अभाषित पुंस्कात् विधानात् श्रवण प्रसंगात् श्रवणः स्यात्। एवं अत्र एवं भूतं व्याख्यानमत्र भवति अत्र कैयटस्य। अग्रे तत्र भाष्यग्रन्थः वर्तते यत्
स्त्रियाः पुंवद् भाषित पुष्कादनु इत्यत्र स्त्रियाः इति यद् ग्रहणं वर्तते तत् अस्तु तावत्। अस्तु तर्हि स्त्रीग्रहणं स्त्री शब्दग्रहणम्। अत्र पुनः अपि विचारः प्रवर्तते। स्त्रियाः ग्रहणं भवान् क्रियते तर्हि अत्र स्त्री शब्दस्य पुंशब्दात् देश इति चेत् सर्वप्रसंगः अविशेषात्। स्त्री शब्दस्य पुंशब्दात् देशः इति पुंवद्भावस्य तात्पर्यम् इति मन्यते चेत् तदा सर्वस्य स्त्री शब्दस्य पुंशब्दात् देशः स्यात्। अस्याय प्राप्नोति अंगारकानां शकुनयः तेषां कालिकाः स्त्रियः कालिका वृन्दारिकाः अंगारक वृन्दारिकाः इति प्राप्नोति। क्षेम वृद्धयः क्षत्रियाः तेषां तनुकेश्यः स्त्रियः तनकेश्यो वृन्दारिकाः क्षेम वृद्धि वृन्दारिकाः एवं रूपेण तत्र प्रयोगः प्राप्नोति। तथैव हंसस्य वरटाः कच्छपस्य दुली ऋष्यस्य रोहित अश्वस्य वडवा पुरुषस्य योषित अत्र सर्वत्र पुंवद्भावस्य प्राप्ति भवितुमर्हेत्। प्रश्नः भवति कथं भवितुमर्हेत् उच्यते अविशेषात् अर्थात् किमपि विशिष्टं स्वरूपं कुत्रापि नास्ति सर्वत्र सामान्यं स्वरूपं वर्तते। तेन यथा तत्र के तथा अत्रापि स्यात्। नहि कश्चित् विशेषः उपादीयते एवं जाति स्त्री प्रत्यय पुंशब्दात् एषः भवति एवं कश्चन विचारः नैव प्रवर्ततः। एवं भूतः स्त्री प्रत्यान्तः शब्दः एव पुंवद्भावं लभते। नहि कश्चित् विशेषः उपादीयते एवं जाति के स्त्री शब्दस्य पुंशब्दात् देशः भवति तत्र अन्यथा भूतस्य न भवति। एवं कश्चन अत्र प्रतिबन्धः नैव आश्रितः। यदा कश्चन विशेषः नैव अत्र दत्तः तर्हि अनुपादीयमाने हि विशेषे सर्वे ये स्त्री प्रत्यान्तः शब्दः तत्र सर्वात्र पुंवद्भावस्य प्राप्तिः भवितुमर्हेत् इति मत्वा अत्र विचारः अत्र प्रवर्तते। तत्र एतन्विषये विचारः क्रियते। कथं भूतः विचारः कथं नाम नोपादीयते यावता भाष्येत पुंस्कात् इत्युच्यते। कथं च नाम न उपादीयते यावत् भाषित पुंस्कात्। यदा भाषित पुंस्कात् इत्युच्यते तर्हि भवान् कथयति यत्र कश्चन विशेषः न दीयते। तत्र भाषित पुंस्कात् इति कथनेनैव उच्यते यत् एवं भूतः स्त्रीप्रयान्तः शब्दः या तत्र पुंसि कदाचित् उक्तः वर्तते कथितः वर्तते सम्पादितः वर्तते स एव शब्दः यदा स्त्रीप्रत्यान्तत्वेन प्रयुज्यते तदा विशेषावस्थायां तत्र पुंवद्भावं लभते। अतएव उच्यते कथं च नाम नोपादीयते यावता भाषित इत्युच्यते। उच्यते भाषित पुंस्कानुपपत्तिश्च यर्थे चायं च पठितः। अर्थात अर्थ विषय अत्र चकारः पठितः वर्तते। भाष्य पुंस्कानुपपत्तिश्च इत्यतो हि अर्थे चायं च पठितः। हि अर्थे अत्र चकारः पठितः वर्तते। सर्वो हि शब्दः भाषित पुंस्कात् परः शक्यः कर्तुम्। सर्वोऽपि शब्दः भाषित पुंस्कात् परः शक्यः कर्तुम्। कथं कर्तुं शक्यः तत्र उच्यते एताः कालिका वृन्दारिकाः इति यदा प्रयोगः भवति तदा भवति एतत् शब्दात् भाषित पुंस्कात् परः। एतत् शब्दात् भाषित पुंस्काः कालिका वृन्दारिका भवति। अत्र कालिका शब्दः अत्र पुंवद्भाव प्रसंगः अत्रापि प्राप्नोति। तर्हि किं करणीयम् उच्यते शब्दग्रहणं न करणीयम् अर्थग्रहणं करणीयम्। अस्तु तर्हि अर्थग्रहणं। यतो हि पूर्वं यः प्रसंगः आसीत् तद्विषये यत् चिन्तनम् आसीत् तत्र स्त्रीग्रहणं स्त्री प्रत्ययग्रहणम् उत स्त्री शब्दस्य ग्रहणम् इति विकल्पत्रयं तत्र आसीत्। आयुषु स्त्र्यर्थस्य ग्रहणम्। अत्र स्त्रीग्रहणविषये स्त्री प्रत्ययग्रहणं
स्त्री शब्दस्य ग्रहणम् आहिषिति स्त्र्यर्थग्रहणम्। अत्र स्त्री शब्दस्य ग्रहणे विषये अत्र ये दोषाः दत्ताः तान् दोषान् अत्र विचार्य भाष्यकारः कथयति अस्तु तर्हि अर्थग्रहणं स्त्र्यर्थग्रहणं करणीयम्। तदा उच्यते अर्थातिदेशे प्रतिषेधानुपपत्तिः। अर्थातिदेशे प्रतिषेधः न उपपद्यते। कथं प्रतिषेधः न उपपद्यते? उच्यते पठिष्यति हि आचार्यः प्रतिषेधम्। यतो हि आचार्यः प्रतिषेधं कथयति। कथं भूतं प्रतिषेधं कथयति? पुंवद्भावात् ह्रस्वत्वं तत्र पुंवद्भावात् ह्रस्वत्वं खिद्धादिकेषु एवं तत्र अग्रे तत्र भविष्यति यत् पुंवद्भावात् ह्रस्वत्वं खिद्धादिकेषु इति स प्रतिषेधः नोपपद्यते। यह प्रतिषेधः वर्तते स नोपपद्यते अर्थात स सिद्धः न स्यात्। कथं सिद्धः न स्यात्? किं कारणम्? उच्यते द्विकार्ययोगः हि नाम प्रतिषेधः। द्विकार्ययोगः नाम अन्यत्र अन्यत्र लब्धावकाशो एकस्मिन् युगपत् प्रवृत्ति सूत्र तत्र शास्त्रद्वयस्य एकस्मिन् एक कालावच्छेदेन युगपत् प्रवृत्तिः भवति तदैव द्विकार्ययुक्तः विप्रतिषेधः अत्र कथ्यते। एवं अत्र द्विकार्ययोगः नाम विप्रतिषेधः न च अत्र एकः द्विकार्ययुक्तः कश्चन एव भूतः नास्ति। शब्दस्य ह्रस्वत्वम् अर्थस्य पुंवद्भावः। ह्रस्वविधानं शब्दस्य भवति, पुंवद्भावः अर्थस्य भवति। अतः अत्र कथम् अत्र अतिदेशः भवितुमर्हति। अग्रे उच्यते किंच सर्वप्रसंगः अविशेषात् इति। सर्वस्य स्त्र्यर्थस्य पुंवद् अर्थः प्राप्नोति इत्येव प्रसंगः स्यात्। तत्र उदाहरणं किम् एतस्य वर्तते। उच्यते अस्या प्राप्नोति अंगारकानां शकुनकयः। अंगारकानां शकुनयः पक्षिणः सन्ति। तेषां कलिकाः स्त्रियः भवन्ति। तेषां स्त्रियः कलिकाः, कलिका नाम धेयः। कालिका वृन्दारिकाः अंगारक वृन्दारिकाः इत्येव रूपेण प्राप्नुयात् स्त्री भाविषति। एवं क्षेमवृद्धयः क्षत्रियाः उच्यन्ते। तेषां तनुकेशः स्त्रियः भवन्ति। तनुकेशः वृन्दारिकाः क्षेम वृद्धि वृन्दारिकाः इत्येव रूपेण प्राप्नुयात्। एवं अग्रेपि तथैव यथा हंसस्य स्त्रियः वरटाः कथ्यन्ते, कच्छपस्य स्त्रियः दुली कथयन्ते, ऋष्यश्च रोहित इति उच्यन्ते, अश्वस्य बडवा इत्युच्यते, पुरुषस्य योषित इत्युच्यते। एतेषु सर्वेषु स्थलेषु स्त्र्यर्थस्य सत्त्वात् अत्रापि पुंवद्भावस्य प्राप्तिः स्यात्। कथं? किं कारणम्? अविशेषात्। नैकश्चित् विशेषः उपादीयते। एवं जातीयकस्त्र्यर्थस्य पुंवदर्थः भवति, अन्यस्य न भवति। यदा कश्चन विशेषः नोपादीयते त अनुपादीयमाने हि विशेषे सर्वस्य स्त्र्यर्थस्य शब्दस्य अत्र पुंवद्भावस्य प्रसंगः प्राप्नुयात्। प्रश्नः भवति कथं नाम नोपादीयते यावता भाषित पुंस्कात् इत्युच्यते। यदा भाषित पुंस्कात् इत्युच्यते तर्हि कस्मिंश्चित् कृते एव तस्य स्त्रीत्वं स्यात्। तथा ते भाषित पुंस्कानुपत्तिश्च भवति। भाषित पुंस्कात् इत्यस्यापि अनुपत्तिर्भवति। न हि अर्थेन पौर्वापर्यम् अस्ति। पौर्वापर्यम् अर्थेन नास्ति। तर्हि अत्र किं करणीयम्? उच्यते
अयं तावत् अदोषः यदुच्यते अर्थातिदेशे विप्रतिषेधानुपत्तिश्च अर्थातिदेशः भवति तत्र नावश्यं द्विकार्ययोगे विप्रतिषेधः किन्तर्हि असम्भवोऽपि भवति स च अत्रास्ति असम्भवः प्रश्नः भवति कोऽसौ असम्भवः उच्यते पुंवद्भावः अभिनिर्वर्तमानः ह्रस्वत्वस्य निमित्तं विहन्ति ह्रस्वत्वम् अभिनिवर्तमानं पुंवद्भावं बाधते एषः असम्भवः भवति तो सति असम्भवे अत्र विप्रतिषेधः युक्तः तो एवं अत्र विचारः प्रवर्तितः अग्रे तावत् कस्यचित् एकदेशिनः उक्तिः वर्तते तत् विषये वयं अपरदिने चिन्तयामः अद्य अत्रैव विरम्यते सर्वेभ्यो नमः जयतु संस्कृतं जयतु भारतम्।